अथ श्री परशुरामाष्टोत्तरं श्रीरामेण विरचितम्। श्रीगुरुभ्यो नमः। हरिः ओम्। रामो राजाटवीवह्नि रामचन्द्रप्रसादकः राजरक्तारुणस्नातो राजीवायतलोचनः रेणुकेयो रुद्रशिष्यो रेणुकाच्छेदनो रणदूतमहासेनो रुद्राणी धर्मपुत्रकः राजत्परशुविच्छिन्न कार्त्यवीर्यार्जुनद्रुमः राताखिलरसोरक्त कृतपैतृकतर्पणः रत्नाकरकृतावासो रतीशकृतविस्मयः रागहीनो रागदूरो रक्षितब्रह्मचर्यकः राज्यमत्नक्षत्रबीज भर्जनाग्निप्रतापवान् राजद्भृगुकुलाम्बोधि चन्द्रमा रञ्जितद्विजः रक्तोपवीतो रक्ताक्षो रक्तलीप्तो रणोद्धतः रणदुत्कुठारो रविभूदण्डायितमहाभुजः रमानाथधनुर्धारी रमापति कलामयः रमालयमहावक्षा रमानुजसल्मुखः रसैकमल्लो रसनाविषयोद्दण्डपौरुषः रामनामश्रुतिस्त्रक्षत्रिया गर्भसंचयः रोषानलमयाकारो रेणुका पुनराननः राधेयचातकाम्बोधो रुद्धचापकलापकः राजीवचरणद्वन्द्वं चिह्नपूतमहेन्द्रकः रामचन्द्रन्यस्ततेजा राजशब्दार्धनाशनः राध्यदेवद्विजव्रातो रोहिताश्वाननार्चितः लोहिताश्वदुराधर्षो रोहिताश्वप्रपावनः रामनामप्रधानार्धो रत्नाकरगभीरधीः राजन्मौञ्जीसमाबद्धं सिंहमध्यो रविद्युतिः रजताद्रिगुरुस्थानो रुद्राणी प्रेमभाजनं रुद्रभक्तो रौद्रमूर्ति रुद्राधिकपराक्रमः रविताराचिरस्थायी रक्तदेवर्षिभावनः रम्यो रम्मगुणो रक्तो रातभक्ताखिलेप्सितः रचितस्वर्णसोपानो रन्धिताशयनवासनः रुद्धप्राणादिसञ्चारो राजद्ब्रह्मपदस्मितः रत्नसूनो महाधीरो रसासुरशिखामणि रक्तसिद्धिरम्यतपा राततीर्थाटनो रसिः रचितभ्रातृहननो रक्षितभ्रातृकोरणी राजापवृतता तेष्टि धेन्वा हर्ता रसा प्रभुः रक्षितब्राह्मसाम्राज्यो रौद्राणी ययध्वजः राजकीर्तिमयच्छत्रो रोमहर्षणविक्रमः राजशौर्यरसाम्बोधि कुम्भसम्भूतिसायकः रात्रिन्दिवसमाजाग्र प्रतापग्रीष्मभास्करः राजबीजोदरक्षोणी परित्यागी रसात्पतिः रसाभारहरो रश्यो राजीवजकृतक्षमः रुद्रमेरुर्धनुर्भुङ्ग क्रुद्धात्मा रौद्रभूषणः
रामचन्द्रमुखज्योत्स्ना मृतकालितहृन्मलः रामाभिन्नो रुद्रमयो रामरुद्रो भयात्मकः रामपूजितपादाब्जो रामविद्वेषिकौतवः रामानन्दो महानामो रामो रामात्मनिर्भिदः रामप्रियो रामतृप्तो रामगो रामविश्रमः रामज्ञानकुठाराप्त राजलोकमहात्माः रामात्ममुक्तिदो रामो रामदो राममङ्गलः मङ्गलं जामदग्न्याय कार्त्यवीर्यार्जुनच्छिदे मङ्गलं परमोदार सदा परशुरामते मङ्गलं राजकालाय दुराधर्षाय मङ्गलं मङ्गलं महनीयाय जामदग्न्याय मङ्गलम् जमदग्नितनुजाय जिताखिलमहिभृते जाज्वल्यमानायुधाय जामदग्न्याय मङ्गलम् इति रामेण कृतं पराभवाब्दे वैशाखशुद्धतृतीयायां परशुरामजन्मोत्सवे रकारादि श्री परशुरामाष्टोत्तरशतं सम्पूर्णम्। श्रीकृष्णार्पणमस्तु।